ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टुज्यमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 22 पाठः गतपाठः प्रवृत्तः। अस्मिन् 22 पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः। स्वादुमिणमुल् इति अर्थः दृष्टः। स्वाद्वर्थेषु क्रियः णमुल् स्यात् एककर्तृकयोः पूर्वकाले इति। ततः स्वादुशब्दस्य मान्तत्वं निपात्यते इत्यपि उक्तं। तस्य विशेषेण प्रयोजनं तत्र अभूततद्भावादिषु दृष्टम्। स्वाद्वीं कृत्वा भुङ्क्ते स्वादुङ्कारं भुङ्क्ते इति। ततः अन्यथा अनव्ययत्वात् तत्र मुमेव न स्यात् इति कृत्वा अत्र मान्तत्वं निपातनीयम् इत्यादि विचाराः व्याख्यादिषु तत्र व्याख्यायां पठिताः। ततश्च सम्पन्नकारं लवणङ्कारम् इति उदाहरणद्वयम् इतोपि पठितं। तत्र उक्तं सम्पन्नलवणशब्दौ स्वादुपर्यायौ वासरूपेण त्वापि नाम वासरूपविधिः अत्रापि भवति इति प्रक्षक्त्वा प्रत्ययोपि भवति। स्वादुं कृत्वा भुङ्क्ते इत्यपि प्रयोगः भवति इति। तदनन्तरम् अग्रे सूत्रं पठितम् अस्माभिः। अन्यथैवं कथमित्थंसु सिद्धः प्रयोगश्चेत् इति। तस्य अर्थः दृष्टः। एषु क्रियः णमुल् स्यात् सिद्धः अप्रयोगः अस्य एवं भूतः चेत् क्रियम् व्यर्थत्वात् प्रयोगानर्ह इत्यर्थः। ततः अन्यथाकारम् एवंकारं कथंकारम् इत्थंकारं भुङ्क्ते एवं रूपाणि दृष्टानि इत्थं भुङ्क्ते इति अर्थः भवति इति तत्र उक्तम्। ततः सिद्धः इति किं नाम सिद्धः प्रयोगः इत्युच्यते। तत् कुतः इति चेत् शिरोऽन्यथा कृत्वा भुङ्क्ते तत्र वैयर्थ्यं क्रियः नास्ति परन्तु अर्थवत्वं वर्तते इति कृत्वा प्रकृतसूत्रेण तत्र णमुल् न भवति इति उक्तं। ततः अग्रे सूत्रं पठितं यथा तथयोरसूया प्रतिवचने इति। तस्य अर्थः दृष्टः। क्रिय सिद्धः प्रयोगः इत्येव अपेक्षितः अत्रापि। असूयया प्रतिवचने गम्यमाने तत्र णमुल् इति प्रत्ययः भवति। यथा तथयोः तत्र उपपदभूतयोः सतोः। तर्हि तत्र उदाहरणं पठितं। यथाकारम् अहं भोक्षे तथाकारं भोक्षे किन्तवानेन इति। ततः कर्मणि दृशि विदोः साकल्ये इति अग्रिमं सूत्रं पठितं। कर्मण्युपपदे णमुल् स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। तत्र उदाहरणं दृष्टं। कन्यादर्शं वरयति। ततः सर्वाः कन्याः इत्यर्थः नाम दृष्ट्वा वर्णनं करोति इति। ब्राह्मणवेदं भोजयति। यं यं ब्राह्मणं जानाति लभते विचारयति तं सर्वं भोजयति इत्यर्थः। ततः यावति विन्दजीवोः इति अग्रिमं सूत्रं पठितं। तत्र यावत् इति उपपदे सति कर्मरूपिणि उपपदे सति विन्दधातोः जीवधातोश्च णमुल् इति प्रत्ययः भवति इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र यावद्वेदं भुङ्क्ते इत्येकम् उदाहरणं। यावल्लभते तावदित्यर्थः तस्य दृष्टः। यावज्जीवम् अधीते इति च अन्यदुदाहरणम् अस्माभिः दृष्टं। ततः चर्मोदरयोः पूरेः इति अग्रिमं सूत्रं पठितं। तत्र चर्मन् इति अपि च उदर इति उपपदे सति कर्म भूतमेव इदम् उभयमपि अपेक्षितं। तदा पूर इति धातोः णमुल् इति प्रत्ययः भवति इति पठितं। चर्मपूरं स्तृणाति उदरपूरं भुङ्क्ते इति उदाहरणद्वयं तत्र दृष्टं। ततश्च
अग्रे सूत्रं पठितं वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् इति। तत्र सूत्रस्य अर्थः दृष्टः। कर्मण्युपपदे पूरे णमुल् स्यादूकारलोपश्च वा समुदायेन वर्षप्रमाणे गम्ये। गोष्पदपूरं वृष्टो देवः, गोष्पदप्रं वृष्टो देवः इति उदाहरणद्वयमत्र ऊलोपविकल्पपुरस्सरम् अस्माभिः दृष्टं। तत्र उक्तम् अस्य इति किम्, उपपदस्य मा भूत् मूषिका बिलप्रं। तत्र उपपदे यः ऊकारः वर्तते मूषिका इत्यत्र, तत्र तस्य ऊकारस्य लोपविकल्पः यथा न स्यात् तदर्थं प्रकृते अस्य इति इदं शब्दस्य षष्ठ्यन्तस्य निवेशः सूत्रे कृतः वर्तते इति तत्र पठितम्। एतावान् विशेषः अस्माकं क्रमे तत्र गते पाठे प्रवृत्तः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। यावत् विन्दजीवोः, यावच्छब्दे उपपदे विन्दतेः जीवतेश्च णमुलित्यर्थः इह पूर्वकारिति न सम्बध्यते। अयोग्यत्वात् अप्रतीतेश्च एवमन्यत्रापि यावज्जीवम् अधीते, यावन्तं कालं जीवति तावन्तं कालमधीते इत्यर्थः। अकर्मकधातुभिर्योगे इति कर्मत्वात् यावच्छब्दात् द्वितीया। चर्मोदरयोः पूरेः, चर्मणि उदरे च कर्मण्युपपदे पूरयते णमुलित्यर्थः। चर्मपूरं स्तृणातीति चर्मपूरयन् छादयतीत्यर्थः। गोष्पदप्रमिति पूरे णमुलिणिलोपे ऊलोपपक्षे च रूपम्। अत्र वृष्टः गोष्पदपूरणक्षमत्वात् अल्पत्वं गम्यते। अस्येति किमिति पूरेरित्यर्थकम्, अस्येति किमित्यर्थः। मूषिकाबिलप्रमिति अस्य इत्यनुक्तौ उपपदे ऊकारस्य लोपः स्यादिति भावः, स तु नापेक्षितः। सम्यक् इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र उत्तरकृदन्तप्रकरणस्यास्य 22 पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे उत्तरकृदन्तप्रकरणस्यास्य 23 पाठः तत्र आरब्धः भवति। अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते चेले क्नोपेः इति। तत्र चेले इति सप्तमी विभक्तेः एकवचनान्तं भवति। क्नोपेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। ततः प्रकृते स्वादुमिणमुल् इत्यतः णमुल्, चर्मोदरयोः पूरेः इत्यतः पूरेः, कर्मणि दृशि विधौ साकल्य इत्यतः कर्मणि, धातोः प्रत्ययः परश्च इति च अनुवर्तते। व्याख्याता तत्र कथयति चेल इत्यर्थग्रहणं व्याख्यानादिति भावः, नाम चेलार्थे गम्यमाने। चेल शब्दः वस्त्रार्थे प्रयुज्यते। अस्तु, अग्रे कथयति क्नुयि शब्दे इति भ्वादौ, नाम धातुः क्षन्तव्यः। क्यूयि इति लिखितवान् अस्ति एषः, तथा नास्ति खलु, क्नुयि इति अस्ति। अतः व्याख्यायां क्यू इति यज्जातमस्ति तत्र नकारः योजनीयः, यकारस्य स्थाने नकारः स्थापनीयः, नाम तद् अशुद्धं। क्नुयि शब्दे इति भ्वादौ पठितः, नाम धातुः अस्माभिः पठितः तत्र। तदाह चेलक्नोपमिति। अस्तु, आदौ सूत्रार्थं पश्यामः। चेलार्थेषु कर्मसूपपदेषु एतादृश अर्थः, नाम चेलशब्द एव अत्र न गृह्यते, अर्थः गृह्यते इति कृत्वा, नाम केवलः चेलशब्दः एव न गृह्यते, तदर्थकाः अन्येपि शब्दाः गृह्यन्ते इति व्याख्यानात् भवति इति उक्तमेव। तर्हि सूत्रार्थः तत्र दृष्टः चेलार्थेषु कर्मसु उपपदेषु। सम्यक्। क्नोपेः णमुल् स्यात् वर्षप्रमाणे अर्थे गम्यमाने। तत्र वर्षप्रमाण ऊलोपश्चास्यान्यतरस्याम् इत्यस्मात् वर्षप्रमाणे इत्यपि अनुवर्तते। वृष्टेः प्रमाणविशेषार्थः अपेक्षितः। सम्यक्। चेलक्नोपं वृष्टो देवः। सम्यक् इति। तर्हि चेल इति उपपदे क्नुयि
क्नूयि इत्येतस्य क्नूय ईदि अस्ति सः धातुः एवं खलु। अतः चेल इति उपपदे सति क्नूयि क्नूयि इत्यस्य य इति अवशिष्यते चेल क्नूय् ततश्च वस्तुतः भ्वादौ वयं पठितः खलु सम्यक्। चेलक्नूय् णमुल् तस्य अम् इति अवशिष्यते चेलक्नूय् अम् सम्यक्। वस्तुतः अर्ति ह्रीव्लीरि क्नूयि क्ष्माय्यातां पुङ्नम् इत्यस्ति खलु, तेन पुगपि भवति खलु। अतः तत्र क्नूय प परन्तु तदेव णिच् अत्र ग्राह्यो वा, सत्यं ग्राह्यः एव। भुहादिस्थः अयं धातुः तथापि णिच् अत्र ग्राह्यः। तर्हि णिचि परतः नाम हेतुमण्णिच् इति एव णिचमत्र स्वीकुर्मः। तर्हि पुगागमः भवति चेल तत्र धातोः पुगागमः, परन्तु ततः अपि पूर्वमत्र णिचमाश्रित्य लघुपदगुणः अपि कर्तव्यः खलु। चेल क्नो इ ततः पुगागमः चेलक्नोप इ चेलक्नोपि णमुल् चेलक्नोपि अ सम्यक्। तत्र णेरणिट् इत्यनेन इलोपः चेलक्नोप अचेलक्नोप न अम् इति चेलक्नोपम् इति भवति, नाम णमुलः अम् इति अवशिष्यते न तु अ इत्येव। चेलक्नोपम् इति सिद्ध्यति। व्याख्याता कथयति शब्दार्थं स्फोरयति शब्दाययन्, मूले कोष्ठके दृश्यते सः पाठः। शब्दाययन् वृष्टो देवः इति वर्षप्रमाणं स्फोरयितुमाह एवं। यथा वर्षण इति तत्र मूले आदौ अन्यानि अपि उदाहरणानि पश्यामः। चेलशब्दार्थे वस्त्रक्नोपम् इतोपि वर्तते वसनक्नोपं। वसनशब्दोपि वस्त्रार्थे अथवा चेलार्थे प्रयुज्यते खलु। वासस इति शब्दोपि अस्ति, अतः सः प्रयोक्तव्यश्चेत् वासः क्नोपम् इत्यपि वक्तुं शक्यते। यथा वर्षण इति मूले पश्यन्तु। यथा वर्षणे शब्दं वस्त्रं शब्दायते तथा अवर्षति इत्यर्थः। नाम तत्र वर्षणेन वस्त्रस्य उपरि यदि वर्षणं जायमानं भवति तदा तत्र कश्चन शब्दः प्रतीयते। तस्य शब्दस्य प्रतीतिः यथा अथवा यावती जायमाना अस्ति तावत् परिमाणेन देवः वृष्टः इति कथयति। इति अर्थस्फोरणं कृतम् इति अस्ति। यतः क्नु इति शब्दार्थकः खलु धातुः, अतः एतादृशः अर्थः अत्र क्रियमाणः वर्तते। कदाचित् छद्यां वृष्टिः पतति तदा शब्दः जायते खलु, न वा? अपि च अग्रिमं सूत्रं भवति, तत्र मूले व्याख्यायाञ्च उभयत्र दृश्यते। निमूलसमूलयोः कषः इत्यस्ति। तत्र निमूलसमूलयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। निमूलश्च समूलश्च निमूलसमूलौ तयोः निमूलसमूलयोः इत्येवं। कषः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः प्रकृते स्वादुमिणुल् इत्यतः णमुल् कर्मणि दृष्टिविधौ साकल् इत्यतः कर्मणि इति धातोः प्रत्ययः परश्च इति च अनुवर्तते। मूले कथयति कर्मणीत्येव, सम्यक् भवतु। तत्र व्याख्यायां कथयति समूलयोः
कषः इति सम्यक्। अग्रे निमूले समूले च कर्मण्युपपदे कषेरण्मुल् इत्यर्थः तावदेव। वर्षप्रमाणार्थः अत्र सम्बध्यते। सम्यक्। तर्हि कषादिषु अनुप्रयोगं वक्ष्यति। अस्तु, परन्तु ततः पूर्वं वक्ष्यति इति व्याख्याता कथयति कषादिषु यथा विध्यनुप्रयोगः इति णमुल् प्रकृतेः अनुप्रयोगं वक्ष्यतीत्यर्थः। सम्यक्। समूलकाशं कषति। न न ततः पूर्वं किम् उक्तवान्? अत्र प्रकरणे पूर्वकालः इति न सम्बध्यते। सम्यक्। समानकर्तृयोः पूर्वकालः इत्येतस्य सम्बन्धः प्रकृते नास्ति। तत्र पूर्वकालः इति यदुक्तं तन्न सम्बध्यते इति भावः। किं ततः पूर्वं किम् उक्तवान्? नाम कथादिषु यथा विध्यनुप्रयोगः, नाम कषादिषु यथा विध्यनुप्रयोगः इति सूत्रं वर्तते, तेन सूत्रेण णमुल् प्रकृतेः अनुप्रयोगं वक्ष्यति, अग्रे वक्ष्यते। अस्तु, सम्यक्। तद् यदा आगमिष्यति पश्यामः। न सम्बध्यते कथयति अयोग्यत्वात् अप्रतीतेश्च इति भावः। नाम पूर्वकालस्य अत्र अप्रतीतिः वर्तते, अयोग्यत्वं वर्तते, अतः न सम्बध्यते इति भावः। कथयति णमुल् प्रकृतेः अनुप्रयुज्यमानधातोश्च पौनरुक्त्यं परिहरति। णमुल् प्रकृतेः अनुप्रयुज्यमानधातोः च पौनरुक्त्यं, पौनरुक्त्यं खलु स्यात्, तद् परिहारं करोति। एकस्यापीति मूले पश्यामः किम्? एकस्यापि धात्वर्थस्य निमूलादिविशेषणसम्बन्धात् भेदः। अग्रे च कथयति तेन सामान्यविशेषभावेन विशेषणविशेष्यभावः। अस्तु, परन्तु आदौ अत्र उदाहरणं दृष्टं खलु। समूलकाशं कषति, तत्र उक्तं कषादिषु अनुप्रयोगं वक्ष्यति। नाम तत्र अवधानं कुर्वन्तु। नाम णमुल् प्रकृतिः, नाम यस्मात् णमुल् प्रत्ययः विहितः, अनुप्रयुज्यमानधातोः सः प्रकृतिकः एव तत्र प्रयुज्यते। णमुल् प्रकृतेः अनुप्रयोगः क्रियते। यथा निमूलकाशं कषति। निमूलकाश इत्यत्र निमूल इति उपपदे सति णमुल् कस्याः प्रकृतेः विहितः? सा प्रकृतिः क्वा अस्ति? सा प्रकृतिः सूत्रे अस्ति। का सा? कष इति अस्ति। अतः तस्याः प्रकृतेः णमुल् इति प्रत्ययः भवति। आदिवृद्धिः भवति। समूलकाशं, समूलकाशं। सम्यक्। ततः णमुलः प्रकृतिः अर्थात् कष इति धातुः यः भवति तस्य अनुप्रयोगः भवति इति अग्रे वक्ष्यते इति उच्यते। अतः वाक्यम् अत्र भवति निमूलकाशं कषति। नाम समूलं तत्र कषणम् अथवा तस्य नाम हिंसार्थकः भवति कषधातुः, तस्य कर्तनादिकं करोति इति भावः। अत एव तत्र उक्तं खलु। नाम तदेव एतादृशं प्रयोगं यदा पश्यामः तदा एव सा शङ्का जायते। किं नाम पौनरुक्त्यं खलु भवति। निमूलकाशं कषति, समूलकाशं कषति। निमूलं समूलं कषति इत्यर्थः। अर्थः कः आयाति? निमूलं समूलं कषति। अर्थः अत्र समानः एव अस्ति। निमूलं समूलं मूलसहिततया कषणं करोति इति भावः। उक्तं खलु मूले एकस्यापि धात्वर्थस्य निमूलादिविशेषणसम्बन्धात् भेदः, नाम भेदो भवति इति भावः। नाम पौनरुक्त्यमत्र अस्ति इति न शङ्कनीयम् इति। नाम पौनरुक्त्यमत्र कुतः नास्ति चेत् एकस्यापि धात्वर्थस्य मूलादिविशेषणसम्बन्धात् भेदः। नाम कष इति यः धातुः अस्ति खलु, सः धातुः निमूलशब्दस्य समूलशब्दस्य च विशेषणत्वेन अत्र स्वीक्रियते। तस्य विशेषणत्वेन तत्र सम्बन्धः निमूलशब्देन समूलशब्देन च सह वर्तते। प्राधान्येन सम्बन्धः। सम्यक्।
अतः विशेषणभेदेन प्रकृते धातुभेदः जायते इति भावः। नाम पौनरुक्त्यं नास्ति। निमूलकषणम् अथवा समूलकषणं यद् वर्तते तेन कषणक्रियायां केवलः भेदः तत्र गम्यमानः भवति। अतः प्रकृते पौनरुक्त्यं तु तथा न मन्तव्यं। तद् व्याख्यातारं पुनः पश्यामः। निमूलसमूलकषणापेक्षया केवलकषणम् अन्यत् इति। केवलं कषणं भिन्नं वर्तते, निमूलकषणं समूलकषणं च भिन्नं वर्तते। अतः प्रकृते पौनरुक्तिं नास्ति। तत्र अन्यद् अपि दृष्टान्तं यच्छति, यथा इन्द्रो महेन्द्र इति भावः। एवं खलु? इन्द्रः, इन्द्रशब्दः उभयत्रापि अस्ति। महेन्द्र इति शब्देपि इन्द्रशब्दः अस्ति। इन्द्रशब्दः तु अस्ति एव इन्द्रशब्दस्वरूपपरः, परन्तु भेदः भवति खलु। इन्द्रः भिन्नः वर्तते, महान् यः इन्द्रः वर्तते सः भिन्नः वर्तते। कदाचित् एकस्मै एव नामद्वयमपि उच्यमानं वर्तते, उच्यमानं स्यात् यदि अपि, तथापि एकत्र महत्त्वं वर्तते, अपरत्र महत्त्वं नास्ति। तद्वत् प्रकृते अपि निमूलसमूलकषणम् एकः भिन्नः विषयः, केवलं कषणम् एकः भिन्नः विषयः। अतः प्रकृते पौनरुक्त्यं नास्ति इति अवगन्तव्यम्। समीचीनम्। तेन सामान्येति मूले पश्यन्तु, तेन सामान्यविशेषभावेन विशेषणविशेष्यभावः। व्याख्याता कथयति निमूलसमूलकषणात्मकं कषणम् इति बोधः। यथा महादेवः देवः इत्यादौ इति भावः। सामान्यविशेषभावेन विशेषणविशेष्यभावः प्रकृते अवगन्तव्यः भवति। नाम समूलतया कषणं, निमूलतया कषणम् इति तु समूलकषणं निमूलकषणम् इति कष इत्येतस्य समूले निमूले एव सम्बन्धत्वात् कष इति धातुः निमूलसमूलयोः एव तत्र विशेषणः सन्तिष्ठति। प्राधान्येन तत्रैव सम्बन्धः तस्य वर्तते। पृथक्तया सामान्येन कषणं यत्र उच्यते, निमूलकषणं समूलकषणम् इति एकः विषयः, सामान्येन कषणम् इति भिन्नः विषयः। अतः एवं रीत्या अत्र सामान्यविशेषभावेन विशेषणविशेष्यभावः धातुद्वयस्यापि तत्र अवगन्तव्यः इति विवक्षा। अतः पौनरुक्त्यम् अस्ति इति न शङ्कनीयम्, आहत्य तदेव अत्र बुद्धौ स्थापनीयम् इति एतावान् विशेषः प्रकृतसूत्रे भवति। ततः अग्रिमं सूत्रमधुना पश्यामः। अग्रे सूत्रं भवति, मूले व्याख्यायां च दृश्यते, शुष्कचूर्णवृक्षेषु पिशः। अत्रापि सर्वत्र अग्रे तदेव यद् अग्रे वक्ष्यते, किं कषादिषु यथाविध्यनुप्रयोगः, तस्य यथाविध्यनुप्रयोगस्य अग्रे इदानीं भविष्यति कषादिषु केषुचित् धातुषु। तत्र सूत्रमस्ति एव, शुष्कचूर्णवृक्षेषु पिशः इति। आम्, शुष्कचूर्णवृक्षेषु पिशः। अत्र शुष्कचूर्णवृक्षेषु इति प्रथमं पदं सप्तम्यन्तं भवति, पिशः इति पञ्चम्यन्तं भवति। तत्र स्वादुमिणमुल् इत्यतः णमुल् इत्यनुवर्तते, कर्मणि दृष्विदोः साकल्ये इत्यतः कर्मणि इत्यनुवर्तते, धातोः प्रत्ययः परश्च इति च अनुवर्तते। मूले कथयति, येषु कर्मसु पिशेरणमुल्। व्याख्यायां कथयति, कर्मस्विति उपपदेष्विति शेषः। सम्यक् इति अस्ति, नाम एते उपपदभूतः अपेक्षितः। अत्र पिशधातोः अनुप्रयोगः केन, यथा कषादिषु यथा विध्यनुप्रयोगः यदग्रे वक्ष्यते इत्यस्ति।
अतः उदाहरणानि पश्यामः। शुष्कपेशं पिनष्टि। एवं खलु? कः अर्थः? नाम शुष्कं पेषणं करोति इति भावः। शुष्कपेशं पिनष्टि, तर्हि शुष्क इति उपपदे सति पिषधातोः णमुल् लघुपदगुणः भवति। शुष्कपेश शुष्कपेशम् अव्ययं भवति। इदम् अपि समूलघातं हन्ति नैव क्षन्तव्यः। शुष्कशब्दः द्वितीयशब्दः चूर्णशब्दः वर्तते खलु। ततः पूर्वं किम् उक्तवान्? अर्थं कथयन् अस्ति खलु। शुष्कपेशं पिनष्टि इत्येतस्य अर्थं कथयति किं? शुष्कं पिनष्टि इत्यर्थः। सम्यक्। अग्रे कथयति चूर्णपेशं वृक्षपेशम् इत्यपि वर्तते। तर्हि चूर्णं निर्माय पिनष्टि, पेषणं करोति। रूक्षपेशं रूक्षं निर्माय पेषणं करोति, तेन पेषणं किञ्चित् उत्तमतया भविष्यति इति अत्र उदाहरणानाम् अर्थाः अवगन्तव्याः। अधुना अग्रिमम् अत्र सूत्रं वयं पश्यामः। व्याख्याता इङ्गितं करोति समूलाकृत्। मूले सूत्रं पश्यामश्चेत् समूलाकृतजीवेषु हन् क्रियग्रहः। सम्यक्। पदच्छेदः द्रष्टव्यः। समूलाकृतजीवेषु इति सप्तम्यन्तं पदं भवति। हन् क्रियग्रहः इति पञ्चम्यन्तं भवति। समूलञ्च अकृतञ्च जीवश्च समूलाकृतजीवाः तेषु एवम् इतरेतरयोगद्वन्द्वः अत्र भवति। हन् क्रियग्रह एतेषां तु तत्र समाहारः भवति। तदेव व्याख्याता कथयति समूलकृतजीवेषां द्वन्द्वः कर्मणि इत्येव नाम अनुवर्तते इत्यर्थः। तत्र स्वादुमिणमुल् इत्यतः णमुल् कर्मणि दृशिबिन्दोः साकल्ये इत्यतः कर्मणि धातोः प्रत्ययः परश्च इति च अधिकाराः लभ्यन्ते। व्याख्याता सूत्रार्थं कथयति मूले तु कर्मणि इत्येव उक्तं। कथयति समूलादिषु कर्मसु उपपदेषु हन् क्रियग्रह एभ्यः णमुल् इत्यर्थः यथासङ्ख्यमत्र एष्यते। नाम यथासङ्ख्यं भविष्यति। अत्र समूल इति उपपदं चेत् हन् धातोः एव णमुल्, तत्र अकृत् इति उपपदं चेत् क्रियधातोः एव णमुल्, जीव इति उपपदं चेत् ग्रहधातोः एव णमुल् इति यथासङ्ख्यनियमः अत्र द्रष्टव्यः। अग्रे कथयति जीवशब्दस्य भावघञ्यन्तत्वे प्राणधारणं गृह्णाति इत्यर्थः। भावघञ्यन्तशब्दः जीव इति वर्तते अत्र धातुः। प्राणधारणं नैव, जीव इत्यत्र जीव इति प्राणने इति धातुः भवति, तस्य प्राणधारण इति धातुः भवति। कथयति जीवति इति गृह्णाति इत्यर्थः स्यात्, न तु जीवन्तं गृह्णाति इत्यर्थः। अस्तु, एतद् वस्तुतः तृतीयस्य उदाहरणस्य विषये उच्यमानमस्ति। वयम् आदौ प्राक्तनानि उदाहरणानि दृष्ट्वा आगच्छामः। समूलघातं हन्ति, अत्रापि यथाविध्यनुप्रयोगः, कषादिषु यथाविध्यनुप्रयोगः इति अनुप्रयोगः भवति इति भावः। नाम तत्र मूलसहितं सर्वं नाशयति इति भावः। समूलघातं हन्ति, तर्हि णमुलि परतः प्रकृते तदेव हो हन्ते ऋणन्येषु इत्यनेन हकारस्य कुत्वनघकारः भवति, उपधादीर्घः भवति, समूलघातम् इति अव्ययं सिद्धं भवति। सम्यक्। ततः अकृतकारं करोति। नाम यानि कार्याणि न कृतानि वर्तन्ते तानि कार्याणि करोति। तर्हि अकृत इति उपपदे सति कृधातोः णमुल् अचुण्यणिति इत्यनेन वृद्धिः भवति। अकृतकार अकृतकार इति सिद्ध्यति। जीवग्राहं गृह्णाति इति अस्ति अग्रिमम् उदाहरणं। नाम
यः जीवः वर्तते तं गृह्णाति, तस्य ग्रहणं करोति इति। अत्र अधुना व्याख्यातारं पश्यामः। जीवशब्दस्य नाम जीव इति शब्दः यः अत्र उपपदभूतः वर्तते, भावघञ् तत्त्वे भावे घञ् प्रत्ययः वर्तते तत्र भावे इत्यादिभिः इत्यादिना केनचन तत्र भावे इति प्रत्ययः वक्तव्यः। प्राणधारणं गृह्णाति इत्यर्थः। प्राणधारणं गृह्णाति नाम प्राणधारणस्य ग्रहणं करोति इति अर्थः स्यात्, न तु जीवन्तं गृह्णाति इत्यर्थः स्यात्। इत्यतः आह जीवति इति जीवः, मूले पश्यन्तु, जीवति इति जीवः। सम्यक्। युगपदलक्षणः कः? व्याख्याता कथयति ननु अकर्तृजकारके यदि पर्युदासात् कथं कर्तृघञ्, कर्तृघञ् कथं कर्तुं शक्यते अकर्तृजकारके इति उक्तं पठितं खलु पूर्वम्। अकर्तृकारके संज्ञायाम् इत्यतः आह इगुपधेति, मूले पश्यन्तु। इगुपदलक्षणः कः? इगुपदज्ञाप्रीकिरः कः इत्यनेन कप्रत्ययः भवति इति भावः, जीवशब्दः सिद्ध्यति इति भावः। जीवन्तं गृह्णाति इत्यर्थः स्पष्टतया अर्थकथनमपि कुर्वन् अस्ति। जीवन्तं गृह्णाति, यः जीवनं कुर्वन् अस्ति तस्य ग्रहणं करोति इति अर्थः अत्र उच्यते। ततः अग्रे अग्रिमं सूत्रम् अधुना द्रष्टव्यं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते, करणे हनः इत्यस्ति। करणे इति सप्तम्यन्तं भवति, हनः इति पञ्चम्यन्तं भवति। तत्र स्वादुमीणमुल् इत्यतः णमुल् इत्यनुवर्तते, धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र सम्बध्यन्ते। तत्र मूले तावत् साक्षात् उदाहरणमेव उक्तं, सूत्रार्थः द्रष्टव्यः। करणकारके उपपदे सति हन् धातोः णमुल् इति प्रत्ययः भवति, सूत्रस्य अर्थः अवगन्तव्यः। पादेन हन्ति, पादघातं हन्ति, तर्हि पाद इति करणभूतः वर्तते, ततः हन् धातोः णमुल् हो हन्तेरण्येषु अचुण्यणिति अतोपधाय इति वृद्ध्यादिकं सर्वं दृष्ट्वा पादघातमिति अव्ययं साधनीयम्। पादेन हन्ति इत्यर्थः, नाम पादेन प्रहारं कृत्वा हन्ति इति भावः, हननं करोति इति भावः। अत्र विशेषः, व्याख्याता यन् पक्षम् आदौ अत्र उपस्थापयन् अस्ति तं पक्षं पठामः। ननु हिंसार्थानां च समानकर्मकाणाम् इत्यनुपदं वक्ष्यमाणसूत्रेण एव सिद्धे किमर्थम् इदं सूत्रम् इत्यतः आह यथा विधि इत्यादि। अग्रे पठिष्यते सूत्रं हिंसार्थानाम् इति। तत्र मूले पङ्क्तिं पठामः। यथा विध्यनुप्रयोगार्थः सन् नित्यसमासार्थोऽयं योगः इति कथयति। अस्तु, अस्याः पङ्क्तेः विवरणं पठामः। व्याख्याता कषादिषु यथा विध्यनुप्रयोगसिद्ध्यर्थः सन् उपपदमतिङ् इति नित्यसमासार्थः अयम् आरम्भः इत्यर्थः। अनुप्रयोगार्थः नित्यसमासार्थश्चेत् नित्यसमासार्थः च इति यावत् अनुप्रयोगः भवतु नित्यसमासः च अत्र भवतु, एतदर्थं प्रकृते अयं प्रयोगः उच्यते, नाम पक्षे वाक्यं न भवति इति। हिंसार्थानाञ्च इति सूत्रञ्च कषादिबहिर्भूतं तस्यत्र प्रवृत्तौ तौ अनुप्रयोगः न स्यात् इति। किं हिंसार्थानाञ्च समानकर्मकाणाम् इति यत् सूत्रं वर्तते, इति सूत्रं कषादिभ्यः बहिः भूतं वर्तते, नाम ततः बहिः भवति, तत् कषादिषु नान्तर्भवति। यथा अत्र कषादयः के, नाम प्रतिसूत्रम् अत्र कश्चन धातुः परिगण्यमानः अस्ति खलु, कषहन्
पिष् इत्यादयः। अतः अनुप्रयोगः न स्यात्। अतः अनुप्रयोगः स्यात् इति एकं प्रयोजनं, नित्यं समासः स्यात् इति च अपरं प्रयोजनम् अस्य सूत्रस्य आरम्भस्य वर्तते। अग्रे कथयति, किञ्च हिंसार्थानाञ्च नाम हिंसार्थानाञ्च समानक्रमकाणाम् इति यदग्रे पठनीयम् इति सूत्रम् उपदंशस्तृतीयायाम् इत्युत्तरं पठितं। तस्य अत्र प्रवृत्तौ तृतीया प्रभृतीन्यन्यतरस्याम् इति वैकल्पिकः उपपदसमासः स्यात् इति भावः। सम्यक्। अतः तदपि नापेक्षितम् इति कृत्वा इदं सूत्रम् अत्र कृतं वर्तते। भाष्ये तु अहिंसार्थं नित्यसमासार्थं च इति स्थितं। तर्हि हिंसार्थानाञ्च इत्यस्य नाम हिंसार्थानाञ्च समानक्रमकाणाम् इत्यस्य को विषयः, तर्हि तस्य कः विषयः भवति भोः इत्यतः आह भिन्नेति। मूले पश्यन्तु, भिन्नधातुसम्बन्धे तु हिंसार्थानाञ्च इति वक्ष्यते। कथयति, णमुल् प्रकृतिभूतहनधात्वपेक्षया धात्वन्तरयोगे तु दण्डोपघातङ्गाः कालयति दण्डेन उपघातम् इत्यत्र हिंसार्थानाञ्च अर्थात् हिंसार्थानाञ्च समानक्रमकाणाम् इत्यस्य प्रवृत्तिर्वक्ष्यते इत्यर्थः। सम्यक्। अतः हिंसार्थानाम् इत्यादि सूत्रस्यापि प्रयोजनमस्ति, प्रकृते करणे हनः इति आरब्धस्य योगस्यापि प्रयोजनमस्ति। सर्वमपि विचिन्त्य ऋषिणा इदम् अत्र अणमुल् प्रपञ्चनं निबद्धं वर्तते इति भावः। सम्यक् भवतु। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते, स्नेहने पिशः। स्नेहने पिशः इति, स्नेहने इति सप्तम्यन्तं भवति, पिशः इति पञ्चम्यन्तं भवति। स्वादुमिणमुल् इत्यतः णमुल् इत्यनुवर्तते। करणे हनः इत्यतः करणे धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। तत्र मूले सूत्रार्थः उच्यमानः वर्तते, स्निह्यते येन, तस्मिन् करणे पिषेर्णमुल् स्यात् इति शेषः। णमुल् इति प्रत्ययः भवति इति वा शेषः। सम्यक्। तर्हि तत्र उदाह्रियते, उदपेष्टं पिनष्टि। स्नेहः ज्ञायते खलु। स्नेहः नाम प्रीतिविशेषार्थे प्रयुज्यते, परन्तु तैलादिषु विद्यमानः गुणविशेषोऽपि स्नेहः इत्युच्यते। सम्यक्। जलादिषु अपि स्नेहः भवति। उदपेशम् इति तत्र आम् उदक इति उपपदे सति पिषधातुः णमुल् भवति, पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः भवति। सम्यक्। तत्र व्याख्याता कथयति, पेषं वासवाहनधिषु च इति उदकस्य उदादेशः। तेन सूत्रेण उदक इति शब्दस्य स्थाने उद इति आदेशः भवति। अन्यथा उदकपेशम् इति उदाहरणं श्रूयेत, परन्तु उदपेशम् इति साधनीयं वर्तते। उदपेशं पिनष्टि, तदेव पिनष्टि नाम अत्र यथाविध्यनुप्रयोगः, कषादिषु यथाविध्यनुप्रयोगः इत्यनेन अनुप्रयोगः णमुल् प्रकृतेः धातोः अत्रापि यथावत् अवगन्तव्यः। अर्थः कः? मूले कथयति, उदकेन पिनष्टि इत्यर्थः। नाम किञ्चन धान्यादिकं वर्तते, तस्य पेषणं सम्यक्तया न जायमानं वर्तते, अतः तत्र स्नेहगुणयुक्तम् उदकं संयोज्य पेषणं करोति इति भावः। उदकेन पिनष्टि। सम्यक्। तदेव इति सूत्रस्य विशेषः भवति। अपि च प्रकृते करणभूतः एव उदकः, करणभूतमेव उदकमपेक्षितम् इत्यपि स्पष्टमेव खलु। यथा करणे हनः इत्यतः करणे इति अनुवर्तते, तदुक्तमेव। समीचीनम्।
अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। हस्ते वर्तिग्रहोः। तत्र हस्ते इति सप्तम्यन्तं भवति। वर्तिग्रहोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। वर्तिश्च ग्रह च वर्तिग्रहौ तयोः वर्तिग्रहोः। पञ्चम्यर्थे एषा षष्ठी भवति। तदेव कथयति व्याख्याता पञ्चम्यर्थे षष्ठी। स्वादुमिणमुल् इत्यतः णमुल् इत्यनुवर्तते। कर्णे हनः इत्यतः कर्णे इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः अग्रे उच्यते, सूत्रार्थः उच्यते। व्याख्याता कथयति पश्यन्तु। हस्त इत्यर्थग्रहणं व्याख्यानात्। अस्तु, नाम हस्त इति शब्दः स्वरूपपरः अपि, परन्तु स्वरूपपरः एव इति न, अस्य पर्यायशब्दाः अपि अत्र गृह्यन्ते इति भावः कथयति। तथा च हस्तार्थक इति लभ्यते। कर्ण इत्यनुवर्तते। दाः हस्तार्थे कर्णे इति मूले हस्तार्थे कर्णे तावदेव उक्तम्। अन्यः सूत्रार्थः तु अस्माभिः पूरणीयः। नाम हस्तार्थे कर्णे उपपदे सति तत्र वृतधातोः ग्रहधातोः च णमुल् इति प्रत्ययः भवति। सम्यक्। तत्र यथा कषादिषु यथा विध्यनुप्रयोगः इत्यनेन अनुप्रयोगोऽपि द्रष्टव्यः। व्याख्याता कथयति कर्णकारकीभूतः, नाम सोऽपि सूत्रार्थं कथयन् अस्ति पूर्णतया। कथयति कर्णकारकीभूतहस्तपर्याये उपपदे ण्यन्तवृतुधातोः ग्रहधातोश्च णमुल् इत्यर्थः। तर्हि ग्रही इति ण्यन्तः गृहीतः वर्तते मूले, न तु इका निर्दिष्टः वर्तते इति व्याख्यातुः अभिप्रायः। अस्तु, ततः हस्तवर्तं वर्तयति इत्यस्ति उदाहरणं। कोऽर्थः? मूले अस्ति हस्तवर्तं वर्तयति, करवर्तं, नाम करवर्तं वर्तयति इति अनुषङ्गः द्रष्टव्यः। अर्थं कथयति हस्तेन गुलिकां करोति इत्यर्थः। एवं खलु इति वृतधातोः विषये वर्तते। नाम वर्तनं कृत्वा गोलिकायाः निर्माणं करोति कश्चन वैद्यादिः इति भावः। अतः हस्तवर्तं वर्तयति, करवर्तं वर्तयति। सम्यक्। इदानीं ग्रहधातोः उदाहरणं। हस्तग्राहं गृह्णाति, करग्राहं गृह्णाति, पाणिग्राहं गृह्णाति। कोऽर्थः? हस्तग्राहं नाम हस्तेन गृह्णाति इति, हस्तेन हस्तं गृह्णाति इति भावः। करग्राहं गृह्णाति, हस्तग्राहं, करग्राहं पाणिग्राहम् इत्यत्रापि गृह्णाति इत्येतस्य अनुप्रयोगः अवगन्तव्यः। समीचीनम्। इति अयम् एतावान् विशेषः एतत् सूत्रे भवति। अग्रे सूत्रं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। स्वे कषः नैव स्वे पुषः इत्यस्ति। तत्र स्वे इति सप्तम्यन्तं भवति, पुषः इति तु पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। मूले कथयति कर्ण इत्येव, नाम प्रकृते तत्र स्वादिमणुमुल् इत्यतः णमुल् इति तु अनुवर्तते एव, कर्णे हनः इत्यतः कर्णे इत्यपि अनुवर्तते। ततः धातोः प्रत्ययः परश्च एते अपि अधिकाराः अत्र सम्बध्यन्ते। व्याख्याता कथयति अर्थग्रहणमिति व्याख्यानादिति भावः। स्व इति अर्थग्रहणं। तेनेति मूले उक्तवान् खलु, तेन स्वरूपे पर्याये विशेषे च
णमुल् इति व्याख्याता कथयति स्वरूपे शब्दे सूत्रार्थं कथयन्नस्ति व्याख्याता पूर्णतया स्वरूपे स्वशब्दे नाम तत्र स्वरूपस्यापि ग्रहणं भवति स्वपर्याये धनादिविषये विशेषेषु स्वविशेषवाचि गवादिशब्देषु च उपपदेषु णमुलित्यर्थः इति एतावान् अर्थः प्रकृते व्याख्यानाञ्च लक्ष्यानुरोधेन भवति लभ्यते कथयति एतच्च स्वं रूपम् इति सूत्रे भाष्ये स्पष्टं स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रे भाष्ये इदं स्पष्टतया उक्तम् अस्ति इति कथयति तत्र स्वशब्दे उपपदे उदाहरति स्वपोषं पुष्णाति कषादिषु यथा विध्यनुप्रयोगः यथा कषादिप्रकरणे वयं स्मः अतः यथा विध्यनुप्रयोगः अत्र द्रष्टव्यः स्वपोषं पुष्णाति व्याख्याता कथयति धनेन पुष्णाति इत्यर्थः पर्याये उपपदे उदाहरति मूले धनपोषं पुष्णाति अनुषङ्गः तत्रापि अवगन्तव्यः धनपोषं पुष्णाति धनेन पोषणं करोति इति भावः इत्यस्ति तत्र गोपोषं पुष्णाति गौः अपि धनं भवति खलु स्वं धनं भवति अतः तादृशगोधनेन पुष्णाति इति भावः व्याख्याता कथयति धनपोषं स्वविशेष उपपदे उदाहरति गोपोषम् इति अस्तु सम्पन्नम् अग्रिमं सूत्रमधुना पठामः मूले व्याख्यायां च सूत्रं दृश्यते अधिकरणे बन्धः इत्यस्ति तत्र अधिकरणे इति सप्तम्यन्तं भवति बन्धः इति प्रथमान्तं भवति स्वादुमिणमुलित्यतः णमुलित्यनुवर्तते धातोः प्रत्ययः परश्च एते च अधिकाराः लभ्यन्ते करणे इति तु न सम्बध्यते अधिकरणे इति आरम्भात् सम्यक् तर्हि कः अर्थः व्याख्यात्रा उच्यते अधिकरणे उपपदे बन्धधातोः णमुलित्यर्थः सम्यक् चक्रबन्धं बध्नाति इति अस्ति कोऽर्थः लभ्यते चक्रे बध्नाति इत्यर्थः मूले उच्यमानः अस्ति खलु अर्थः चक्रे बध्नाति चक्रे बन्धनं करोति इति भावः सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे अग्रिमं सूत्रं पश्यामः तत्र सूत्रं दृश्यते मूले व्याख्यायां च संज्ञायां सम्यक् तत्र स्वादमिणमुलित्यतः णमुलित्यनुवर्तते अधिकरणे बन्धः इत्यतः बन्धः इति अनुवर्तते धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते सम्यक् संज्ञायामिति सप्तम्यन्तं भवति मूले व्याख्यायां चापि दृश्यते अस्तु तत्र सूत्रार्थः उच्यमानः वर्तते मूले बध्नातेरणमुल् स्यात् संज्ञायां तर्हि बन्धधातोः पूर्वमेव खलु भवति पूर्वमेव साधितं खलु चक्रबन्धं बध्नाति तर्हि इदं कुतः नाम संज्ञायां तेनैव न सिद्ध्येत वा इति कथयति अनधिकरणार्थ आरम्भः तर्हि कृतप्रत्ययाः संज्ञायामपि भवितुमर्हन्ति भवन्ति एव इत्यपि अत्र ज्ञायते सम्यक् अनधिकरणार्थ आरम्भः सम्यक् तर्हि क्रौञ्चबन्धं बद्धः एवं खलु नाम तत्र क्रौञ्चबन्धनेन अयं बद्धः वर्तते इति भावः अतः क्रौञ्चबन्धं बद्धः नाम काचित् कश्चन क्रियाविशेषः तस्याः क्रियायाः नाम क्रौञ्चबन्धम् इति प्रसिद्धः क्रिया स्यात् संज्ञात्वेन नाम अभिधानत्वेन व्यवह्रियमाणा स्यात् तत्र संज्ञायां गम्यमानायाम् अत्र णमुल् भवति बन्धं
नाम अम् अर्थात् णमूलः अम् अवशिष्यते तत्र यः सः। सम्यक्। इतोपि सन्ति उदाहरणानि मूले किं मयूरिकाबन्धं बद्धः इति अनुषङ्गः अत्रापि द्रष्टव्यः। मयूरिकाबन्धं बध्नाति अथवा बद्धः इत्युक्तः वर्तते। बद्धधातोः क्तान्तेन अनुप्रयोगः दृश्यते प्रथम उदाहरणे। तर्हि मयूरिकाबन्धं बद्धः इति अस्ति। मयूरिकायाः यद् बन्धनं वर्तते तेन बन्धनेन बद्धः वर्तते अयमिति भावः। अट्टालिकाबन्धं अट्टालिकायाः बन्धनेन बद्धः वर्तते इति भावः। बन्धविशेषाणां संज्ञाः एताः। आमाम्, अधुना स्पष्टम् अभूत्। बन्धविशेषाः केचन भवन्ति, तेषां बन्धानाम् इयं संज्ञा वर्तते इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। तत्र व्याख्यायाम् इङ्गितं करोति कर्त्रोः। मूले पश्यामश्चेत् कर्त्रोर्जीवपुरुषयोर्नशिवहोः इति अस्ति सूत्रम्। तत्र कर्त्रोः सप्तमी विभक्तेः द्विवचनान्तं भवति। जीवपुरुषयोः इत्यपि सप्तमी विभक्तेः द्विवचनान्तं भवति। नशिवहोः इति तु षष्ठ्यन्तं भवति। षष्ठीविभक्तेः पञ्चमी इति अर्थः तत्र भवति। पञ्चम्यर्थे षष्ठी इति भावः। जीवश्च पुरुषश्च जीवपुरुषौ तयोः जीवपुरुषयोः कर्ता च कर्तारौ तयोः कर्त्रोः इति प्रथमस्य पदस्यापि विग्रहः शक्यते कर्तुम्। अस्तु। नशिश्च वह च नशिवहौ तयोः नशिवहोः। सम्यक्। इत्येवं विग्रहः। ततः व्याख्याता कथयति नशिवहोः इति पञ्चम्यर्थे षष्ठी। अस्तु। प्रकृते किं किम् अनुवर्तते इति चेत् स्वादुवीणुमुलित्यतः णमुलित्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः सन्ति एव। व्याख्याता सूत्रार्थं कथयति कर्तरि जीवे उपपदे नशेः नाम प्रकृते यथासङ्ख्यं नियमः अस्ति। कर्तरि जीवे उपपदे नशेः कर्तरि पुरुषे उपपदे वह धातोः णमुलित्यर्थः यथासङ्ख्यमनुदेशः समानम् इति भावः। सम्यक्। किमुदाह्रियते? जीवनाशं नश्यति। अत्रापि कषादिषु यथा विध्यनुप्रयोगः इत्यनेन अनुप्रयोगः अवगन्तव्यः। जीवनाशं नश्यति कः अर्थः? नाम जीवः यः वर्तते सः नश्यति, नाशं प्राप्नोति इति भावः। तदेव कथयन्नस्ति अग्रे जीवो नश्यति इत्यर्थः। पुरुषवाहं वहति, पुरुषो वहति इत्यर्थः। इति णमुलन्ताः प्रयोगाः अत्र सन्ति। उभयत्रापि नाशं वाहं अत उपधायाः इत्यनेन उपधा वृद्धिः न विस्मर्तव्या। सम्यक्। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति ऊर्ध्वे शुषि। मूले पश्यामश्चेत् ऊर्ध्वे शुषि पूरोः इति अस्ति। ऊर्ध्वे इति सप्तम्यन्तं भवति। शुषि पूरोः इति तत्र षष्ठ्यन्तं भवति। पञ्चम्यर्थे षष्ठी। शुषिश्च पूरिश्च शुषिपूरौ तयोः शुषिपूरोः। एवम् इति चिन्तयामि। पश्यामः। ऊर्ध्वे कर्तरि इति नाम किम् अनुवर्तते अत्र? तदेव प्रकृते णमुलः अनुवर्तनं भवति स्वादुमीणुमुलित्यतः। कर्त्रोर्जीवपुरुषोः इत्यतः कर्त्रोः इति वचनविपरिणामेन कर्तरि इति एकवचनान्ततया अनुवर्तते। मूले तु कथ्यते ऊर्ध्वे कर्तरि। व्याख्याता कथयति उपपदे शुषेः पूरेश्च। कर्तरि उपपदे इति वक्तव्यं। कर्तरि उपपदे शुषेः पूरेश्च णमुल् इति शेषः। सम्यक्।
ऊर्ध्वे कर्तरि उपपदे इति भावः। तद्मूले स्पष्टतया उक्तमेव अस्ति। तर्हि उदाह्रियते तत्र किम् ऊर्ध्वशोषं शुष्यति। तर्हि ऊर्ध्व इति उपपदात् शुषधातोः णमुल् लघुपदगुणः भवति पुगन्तलघुपदस्य च इत्यनेन ऊर्ध्वशोषम् इति लभ्यते। ऊर्ध्वशोषं शुष्यति। व्याख्याता न मूले अर्थं कथयति वृक्षादिः ऊर्ध्वम् एव तिष्ठन् शुष्यति इत्यर्थः। नाम न पतितः वृक्षः यथा अस्ति तथैव तथा ऊर्ध्वस्थितावेव तिष्ठन् शुष्यति, शुष्कः भवति, कश्चन रोगः तत्र जातः तडित्पतिता वा अथवा किमपि इति उदाहरणस्य अर्थः। तर्हि ऊर्ध्वभूतः कर्ता अत्र वृक्षः एवं खलु इति धातुसम्बद्धम् उदाहरणं। पूर्वधातुसम्बद्धम् उदाहरणम् अस्ति ऊर्ध्वपूरं पूर्यते। ऊर्ध्व उपपदे सति पूर्वधातोः णमुलि ऊर्ध्वपूरम् इति सिद्ध्यति। ऊर्ध्वमुख एव घटादिवर्षोदकादिना पूर्णो भवति इत्यर्थः इति उदाहरणस्य अर्थः उच्यमानः वर्तते। ऊर्ध्वमुख एव घटादिः क्षन्तव्यम् ऊर्ध्वमुख एव घटादिः सत्यं वर्षोदकादिना आदिना तत्र अन्यदपि किमपि गृहीतुं शक्यते। पूर्णो भवति इत्यर्थः। घटः स्थापितः सः अधोमुखः न स्थापितः, ऊर्ध्वमुखः सन् स्थापितः वर्तते। अतः तत्र ऊर्ध्वपूरं पूर्यते। यथा विद्यन् कषादिषु यथा विद्यनुप्रयोगः इति अत्रापि अनुप्रयोगः वर्तते एव। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति उपमाने। मूले पश्यामश्चेत् उपमाने कर्मणि च उपमाने इति सप्तम्यन्तं भवति, कर्मणि इति सप्तम्यन्तं भवति, च इति अव्ययपदं भवति। स्वादमिणमुलित्यदहणमुलित्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। तत्र सूत्रार्थः उच्यमानः अस्ति व्याख्यात्रा। कर्तरि कर्मणि च उपमाने उपपदे कर्ता भवेत्, कर्म वा भवेत्, परन्तु उपमानभूतः भवेत्। धातोः णमुल् प्रत्ययः भवति। धातुः तु यः कोऽपि प्रचलति, क्लेशो नास्ति इत्यस्ति। मूले उक्तं चात् कर्तरि। अस्तु, सूत्रार्थः दृष्टः एव। उदाह्रियते घृतनिधायन् निहितं जलं। तर्हि तत्र घृत इति उपपदे सति नीपूर्वकात् धातोः णमुल् आतो युक्तन् घृतोः इत्यनेन युगागमः अपि भवति। घृतधायम् इति रूपं तत्र सिद्धं भवति। कोऽर्थः कथयति मूले घृतमिव सुरक्षितम् इत्यर्थः। इदं जलं घृतमिव सुरक्षितं निहितं वर्तते इति भावः। निहितमिति अनुप्रयोगः क्तान्तपरतया वर्तते। सम्यक्। अजकनाशन्नष्टः एवं खलु। अजक इव नष्ट इत्यर्थः। नाम तत्र उपमाने कर्मणि कर्तरि च इति अस्ति खलु। तर्हि उपमाने कर्ता उपमानत्वेन गृहीतः यस्मिन् उदाहरणे तदुदाहरणं घृतमेव सुरक्षितमित्यर्थः। तत्र नैव घृतनिधायम् इत्यत्र घृतं तत्र कर्तृत्वेन गृहीतं वर्तते। अजकनाशन्नष्टः इत्यत्र कर्मत्वेन गृहीतं वर्तते। नैव प्राक्तनम् उदाहरणं कर्मत्वेन, इदं तु कर्तृत्वेन वर्तते। अपरं यद् उदाहरणं वर्तते नाम तत्र उपमानपदं कर्तृभूतम् इति भावः। अजकनाशन्नष्ट अजक इव नष्ट इत्यर्थः। सम्यक्। नाम यथा अजः नष्टः भवति, छागः वा, तद्वत् नष्टः इति भावः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अनुप्रयोगविधायकं यत् सूत्रं वर्तते तद्वयम् अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अयम् अस्माकं क्रमे 13 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।